सायङ्कालः साई संस्कृतपाठशालातः सर्वेषां सुस्वागतम्। मम नाम सुकन्या, समासा कक्षायाः कोआर्डिनेटर् अस्मि। बुधवासरे गुरुवासरे सायङ्काले 6 वादने समासकक्षा वारद्वयं भविष्यति। इदानीं कक्षायाः कानिचन नियमानि वदामि, कृपया अनुसरणं करोतु इति प्रार्थना। श्रूयते वा? आं भगिनी श्रूयते। श्रूयते वा? सम्यक् श्रूयते वा? Lot of disturbance. No disturbance भगिनी, nothing. So श्रूयते वा सम्यक् इदानीं? श्रूयते भगिनी। आमां भगिनि। ओके, बुधवासरे गुरुवासरे सायङ्काले 6 वादने समासा कक्षा वारद्वयं भविष्यति। अस्तु वा? इदानीं कक्षायाः कानिचन नियमानि वदामि, कृपया अनुसरणं करोतु इति प्रार्थना। प्रथमं, कक्षा मध्ये सर्वे तूष्णीं भूत्वा म्यूट् मध्ये एव तिष्ठन्तु इति प्रार्थना। द्वितीयं, कोऽपि संशयम् अस्ति चेत् हस्तम् उन्नयन्तु। एकः टापिक् समाप्तं भविष्यति, तदनन्तरं शिक्षिका संशयनिवार्तम् अवकाशं दास्यति, तत्समये पृच्छन्तु। अस्तु वा? सर्वे नियमाः पालनीयाः इति अहं प्रार्थनां करोमि। किमर्थम् इति वदामि, किमर्थं तूष्णीं भवतु इति वदामि। प्रथमं, मध्ये वार्ता भविष्यति चेत् शिक्षिकायाः पाठनं स्थगितं भविष्यति। तदनन्तरं कक्षायाः रेकार्ड् प्रचलन् अस्ति, तदेव डिस्टर्ब् भविष्यति। अतः एव नियमाः पालनं कुर्वन्तु इति अस्माकं प्रार्थना। कक्षायाः आरम्भं कुर्मः। अस्तु वा? वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सो समासा कक्षायाः शिक्षिका नम्रता पुत्री अस्ति। सा अस्माकं पाठशालायाम् एव पठित्वा शिक्षिका भूत्वा संस्कृतमातुः सेवां कुर्वती अस्ति। बहु श्लाघनीयः विषयः अस्ति। नम्रता पुत्री आगत्य कक्षा स्वीकरोतु इति प्रार्थना। सर्वे कोऑपरेशन् करिष्यन्ति इति अहं मन्ये। धन्यवादाः। नम्रता भगिनी आगच्छन्तु कृपया। धन्यवादः। अस्तु, नमः सर्वेभ्यः। अहं प्रार्थनां करोमि। सरस्वती नमस्तुभ्यं वरदे कामरूपिणे विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अस्तु, आदौ किञ्चित् वक्तुम् इच्छामि। यत् सुकन्या भगिनी उक्तवती तदेव अहं वक्तुम् इच्छामि। किं भवति, सर्वे अन्म्यूट् कृत्वा वदन्ति चेत् कोलाहलः भविष्यति। तदर्थमेव यदा अहम् अवसरं दास्यामि प्रश्नं प्रष्टुं वा किमपि वक्तुम् अहम् अवसरं दास्यामि, तदा सर्वे अन्म्यूट् कृत्वा अहं वदामि अहं पृच्छामि इति मा वदन्तु, किन्तु हस्तम् उन्नयन्तु। लिफ्ट युवर हैंड्स, that is raise your hands. You have an option called raise hand, so you can use that. अहम् आह्वयिष्यामि, अहं द्रष्टुं शक्नोमि के हस्तम् उन्नीतवन्तः इति अहम् आह्वयिष्यामि। स्पष्टम् इति मन्ये। अस्माकं कक्षाम् आरम्भं कुर्मः। मम नाम नम्रता अस्ति। सा भगिनी उक्तवती अहं नम्रता अस्मि। यथाशक्ति अहं पाठयिष्यामि।
अहमपि छात्रा, संस्कृतभाषायाः छात्रा एव। यत् जानामि तत् पाठयिष्यामि। धन्यवादः। स्क्रीन् दृश्यते वा? आम् मान्ये। आम् भगिनि। आं भगिनि। धन्यवादः। आदौ के सर्वे म्यूट् भवन्तु। अस्तु, के पठितुम् इच्छन्ति ते हस्तम् उन्नयन्तु। प्लीज रेज योर हैंड्स दोज ऑफ यू आर इंटरेस्टेड इन रीडिंग। ललिता भगिनी। नमस्ते भगिनि, नमस्ते सर्वेभ्यः। नमस्ते भगिनी। पठतु भगिनी। आनो भद्राः कृतवो यन्तु विश्वतः ऋग्वेदः। एकनिमिषम्। आनो भद्राः क्रतवो यन्तु विश्वतः ऋग्वेदः। पदविभागः कर्तुं प्रयासं करोतु। आ नः भद्राः क्रतवः यन्तु विश्वतः। अस्तु। समासाः क्षम्यतां सन्धयः सन्ति तत्र किल? आं भगिनि। के नः ते? नः अधिकं भद्राः विसर्गसन्धि। क्रतवः नम्रता भगिनी एकनिमिषम् ಐಪ್ಯಾಡ್ ಕ್ಲೀನ್ ಆಗಿ ಕಾಣಿಸ್ತಿದೆ, ಅರ್ಧ ಕಾಣಿಸ್ತಿದೆ. ಅದು ಸ್ಕ್ರೀನ್ ಓರಿಯಂಟೇಶನ್ ಈ ಕಡೆ ಲ್ಯಾಂಡ್ಸ್ಕೇಪ್ ಆಗಿ ಮಾಡ್ತೀರಾ ಆಂಟಿ? ಪೋರ್ಟ್ರೇಟ್ ಇಂದ ನಮಗೆ ಕಾಣಿಸಲ್ಲ, ಸ್ಕ್ರೀನ್ ಕಾಣಿಸಲ್ಲ. No, I have done it purposefully so that it should not be visible, so that I can know what sandhis you know. ಏಕ ನಿಮಿಷ ಮಾತಾ. No, if you do it, it will be big. Landscape ಅಲ್ಲಿ ಮಾಡಿದ್ರೆ you can zoom in, that is fine. If you keep it in landscape, it will be big for everyone else. ಏಕ ನಿಮಿಷ ಮಾತಾ. ಮಾತಾ ಏಕ ನಿಮಿಷ. Yeah, this is perfect. माता माता एक निमिष माता. वदतु वदतु वदतु. व्हाट्सएप में प्रेषितवती अम्मा दिस पीडीएफ. अहं तदनन्तरं कक्षायाः अनन्तरं प्रेषयिष्यामि. इदानीं तस्य चिन्तनं मास्तु. अहं यत् वदामि तत् श्रोतुं प्रयासं करोतु. What I'm trying to tell is, do not think about the over you will send it. Yeah, don't worry. अस्तु, सर्वे म्यूट् भवन्तु. थैंक यू माता. धन्यवादः माता. धन्यवादः. भगिनी, का भगिनी वदति? ललिता. ललिता भगिनी. अहं कंटिन्यू करोमि वा? करोतु करोतु. नः अधिकं भद्राः, that becomes no भद्राः. विसर्गसन्धि, विसर्गस्य स्थाने उकारं भवति, अ प्लस् उ ओ भवति, नो भद्राः भवति. तत्र आदौ विसर्गसन्धि उत्वं भवति, तदनन्तरं गुणं भूत्वा ओकारः भवति. कुत्र उत्वं भवति भगिनी? विस्मृतवती वा? विस्मृतवती भगिनी. न विस्मरणीयं किल? किमर्थम् इत्युक्ते समासान् अध्येतुं सन्धयः निश्चयेन अध्येतव्यमेव. तदर्थं. Screen is partly seen, not completely seen. भगिनी, तदेव अहम् उक्तवती किल? That's what I told. I'm not presenting the whole screen. If I present the whole screen, you people will read it as it is. I want you to tell. Can't see little also. विसर्गः लोपः अस्ति. नः विसर्गः लोपः अस्ति. सर्वे म्यूट् भवन्तु. ललिता भगिनी. भगिनी, अहमस्मि. न जानाति वा कुत्र भवति इति? विस्मृतवती भगिनी. अकारयुक्तविसर्गस्य परे यदा अकारः वा मृदुव्यञ्जनम् अस्ति चेत् विसर्गस्य स्थाने उकारः आदेशः भवति, गुणं भूत्वा ओकारः. तत्र पश्यतु, नः इत्यत्र अकारयुक्तविसर्गस्य परे भ इति मृदुव्यञ्जनं किल? अतः नो भद्राः इति आसीत्. अस्तु, तदनन्तरं क्रतवः अधिकं यन्तु, तदेव अकार विसर्गस्य विसर्गयुक्त अकारः
विसर्गयुक्त तस्य अकारः followed by तस्य मृदुव्यञ्जनं परे मृदुव्यञ्जनं तस्य परे मृदुव्यञ्जनम् अस्ति अतः उकारम् आगच्छति अनन्तरं गुणं भवति अकारः प्लस् उकारः ओ भवति सो क्रतवो भवति बहु उत्तमं धन्यवादः भगिनी एकं प्लस् मध्ये अधिकं योजयन्ति अधिकं न वाट् आल्टर्नेटिव् विल् टेल् फार् प्लस् संस्कृतम् अधिकमेव परे अधिकमेव नः परे योगः योगः சொல்லலாம் योगः Please, all of you mute yourself until and unless I call out your name. Please do not talk so that we'll not have disturbance. Astu. Agre Hina Mehta Bagini va Hina Mehta Bagini. Shigram unmute krutva patatu. आं भगिनि अन्वयः भद्राः क्रतवः विश्वतः नः आयन्तु अन्वयार्थः भद्राः अकारान् पुल्लिङ्ग अकारान्तः आम् अकारान्तः वदतु अकारान्तः पुल्लिङ्गः प्रथमा विभक्ति बहुवचन शोभनाः मङ्गलकराः भगिनी म्यूट् भवतु ध्वनिः अस्ति अतः सत्यलक्ष्मी भगिनी नमस्ते मान्ये पठतु भगिनी अन्वयार्थः भद्राः अकारान्तपुल्लिङ्गः प्रथमा विभक्ति बहुवचनं शोभनाः मङ्गलकराः क्रतवः उकारान्तपुल्लिङ्गः प्रथमा विभक्ति बहुवचनं विषयाः विचाराः विश्वतः विश्वः प्लस् विश्व प्लस् तसिल् पञ्चम्यर्थे अस्तु विश्व प्लस् तसिल् पञ्चम्यर्थे प्रपञ्चतः नः दकारान्त त्रिलिङ्गः दकारान्त त्रिलिङ्गः द्वितीया विभक्ति बहुवचनम् अस्मान् आयन्तु आ उपसर्गपूर्वकः ई धातुः लोट् परस्मैपदी प्रथमपुरुष बहुवचनम् आगच्छन्तु धन्यवादः तत्र सूक्तेः अन्वयः कः भद्राः क्रतवः विश्वतः नः आयन्तु तत्र भद्राः इत्युक्ते किं शोभनाः अथवा मङ्गलकराः ऑस्पीशियस् क्रतवः इत्युक्ते विचाराः विषयाः विश्वतः लोकतः फ्रम् द यूनिवर्स् ऑफ द वर्ल्ड नः इत्युक्ते किं वयम् अस्मत् शब्दं जानीमः किल अत्र द्वितीया विभक्त्यां पञ्चमी क्षम्यतां चतुर्थी विभक्त्याम् अपि च षष्ठी विभक्त्यां रूपद्वयम् अस्ति अत्र तत्र अस्मान् इति रूपस्य अस्मान् इति रूपस्य अन्यरूपम् अस्ति नः इति अतः नः इत्युक्ते अस्मान् आयन्तु इति लोट् लकार रूपमस्ति आ उपसर्गपूर्वकः इन् गतौ धातुः तस्य रूपमस्ति ई इति ई धातुः परस्मैपदी प्रथमपुरुषस्य बहुवचनान्तमस्ति आयन्तु तस्य अर्थः अस्ति आगच्छन्तु इति इदानीम् अर्थः कः सकलविश्वात् मङ्गलकराः विषयाः अस्मान् प्रति आगच्छन्तु प्रपञ्चस्य सर्वाभ्यः दिग्भ्यः शोभनाः विचाराः अस्मान् प्रति आगच्छन्तु
तत्र किम् इत्युक्ते लोके याः मङ्गलकराः विषयाः सन्ति ते सर्वे अस्मान् प्रति आयन्तु इति अर्थः. Let noble thoughts come to us from all sides. अत्र एकम् अन्यं विषयं वक्तुम् इच्छामि. संशयः भवेत्. आ इति पृथक् अस्ति. कथम् आयन्तु इति अभवत् इति. एषा सूक्तिः ऋग्वेदतः स्वीकृतः किल. वेदे बहुत्र उपसर्गः पृथक् दृश्यते. क्रियापदात् पृथक् दृश्यते. यदा वयम् अन्वयः कुर्मः तदा वयमेव स्वयं योजयामः. किं योजयामः? उपसर्गः अपि च क्रियापदम्. अतः तत्र आयन्तु इति आगतम्. तत्र अस्माकं पाठ्यक्रमे तादृशं दत्तम् अस्ति. भगिनी क्षम्यताम्, एतत् अन्वयरचना किम् अस्ति भगिनी? पुस्तके अस्ति वा? सूक्तिः भगिनी. ओ सूक्तिः, धन्यवादः भगिनी, क्षम्यताम्. क्रियापदम् इस् आयन्तु वा? क्रियापदम् महोदय, अहम् अवसरं दास्यामि, कृपया म्यूट् भवतु. तत्र अन्यरूपेण अपि अन्वयः कर्तुं शक्यते. तत् कथम् इत्युक्ते आनः भद्राः क्रतवः विश्वतः यन्तु. अत्र उपसर्गः पृथक् एव अस्ति. तत्र आ इति एक्स्लमेटरी इव, नः इत्युक्ते अत्र अस्माकम्. अतः अत्र अन्यत् रूपेण अपि वक्तुं शक्नुमः. अस्माकं शोभनाः विचाराः प्रपञ्चे प्रसरन्तु. बिकास् नः कैन् बी आल्सो इन् षष्ठी विभक्ति. यू कैन् टेल् अस्माकं शोभनाः विचाराः प्रपञ्चे प्रसरन्तु. द अदर् टैप् आफ् अन्वया and the meaning is let our noble thoughts spread across the universe. When you interchange the meaning of naha here, asman to asmakam, and when upasarga is taken separately, then it means that let our noble thoughts spread across the universe. But in our textbook it's given in this way, so let us take it this way. If you are interested in knowing the other way too, I have pinned the link in my notes, so you can go through it. तदनन्तरम् अहम् ई इति धातोः रूपाणि दत्तवती. लट्लकारे कथं रूपाणि प्रचलति, लोट्लकारे कथम् इति. अपि च अत्र अहं तात्पर्य दिग्भ्यः इति उपयुक्तवती. दिक् इत्युक्ते डैरेक्षन्. तस्य प्रातिपदिकम् अस्ति दिश् इति. स्त्रीलिङ्गरूपाणि अहं दत्तवती अत्र. इदानीं संशयः अस्ति चेत् हस्तम् उन्नयन्तु. इफ् यू हेव् डौट्स् यू कैन् रेज योर हैंड्स नौ. Ma'am, what did you say about क्रियापदम् एकनिमिषं सर्वे मा वदन्तु इति अहम् अनेकवारम् उक्तवती. अपि च तदेव कुर्वन् अस्ति विश्वनाथ पिलुट्ला महोदय. नमस्ते मान्ये. नमस्ते. द्वितीयार्थे यत् उक्तवती भवती, तत्र आ पदस्य अर्थं किं भवति? अत्र आयन्तु इत्युक्ते आगच्छन्तु. किन्तु यदा भवान् अन्यरूपेण अन्वयः करोति तदा अ इत्युक्ते इट्स् लैक् एन् अव्ययं. यू टेल् अहो हो इन् इंग्लिश, राइट? When you use an exclamatory, hooray, you use them. In the same way, a can be considered as a exclamatory phrase. धन्यवादः. गोदा भगिनी, संशयम् अस्ति वा? नास्ति वा? शेखर महोदय. क्रियापदं सूक्ति व्हाट इज दैट? पश्यतु, तत्र यन्तु इति अस्ति किल महोदय. यन्तु. किन्तु वेदेषु किं भवति इत्युक्ते बहुत्र दृश्यते यत् उपसर्गं पृथक् भवति. अत्र उपसर्गम् आ इति, यन्तु पृथक् अस्ति. यदा वयम् अन्वयं कुर्मः तदा वयमेव स्वयं योजयामः आयन्तु इति.
आयन्तु इत्युक्ते आयन्तु इत्युक्ते कम् फ्रम् आल् सैड्स्. आगच्छन्तु कम् इति अर्थः. ओके, आयन्तु क्रियापदम्. अस्तु, धन्यवादः. नागराज कुमार महोदय. Just I want to share an information that Asmat Shabdam Naha is also there in the Gayatri Mantra. Diyo yo naha prachodayat. With Sandhi it becomes Diyo yo no prachodayat. धन्यवादः महोदय. विनीता भगिनी. महोदय क्रतवः उकारान्त कथमस्ति? शब्दः किमस्ति? गुरुः गुरु गुरवः, क्रतुः क्रतु क्रतवः. गुरुशब्दवत् प्रचलति. स्पष्टं वा? धन्यवादः. संशयः नास्ति चेत् अग्रे गच्छामि. नास्ति इति मन्ये. अग्रे सरामः. इदानीं समासं प्रति गच्छामः. अस्तु. समासः इति विषयः कोविदास्तरे बहुमुख्यः विषयः. अतः सर्वे सावधानं शृण्वन्तु, अवगच्छन्तु. प्रथममेव सर्वम् अवगमनीयम् इति नास्ति. यदा अहं कोविदास्तरे आसं तदापि किञ्चित् एव अवगत्य अहं पठितवती. भवन्तः अपि तादृशमेव कुर्वन्तु, निरासं न भवन्तु इति अहम् आदौ एव वक्तुम् इच्छामि. तत्र समासः, समासस्य प्रस्तावः, इंट्रोडक्शन टू समास. आदौ समासः इत्युक्ते किम्? अहं कानिचन पदानि लिखामि. दृश्यते किल स्क्रीन् मध्ये? म्यूट् भवन्तु. तत्र अहं पदद्वयं लिखितवती किल. राजपुत्रः देवदूतः. अत्र यदा वयं पश्यामः राजपुत्रः देवदत्तः इत्यत्र यत् ज्ञायते तत्र पदद्वयम् अस्ति. एकस्मिन् पदे एव पदद्वयम् अस्ति. तत्तु अवगन्तुं शक्नुमः किल. तत्र तादृशानि पदानि यदा पश्यामः तथा ज्ञायते तत्र समासः अभवत् इति. इदानीं पश्यामः समासः इत्युक्ते कः. अनेकस्य पदस्य एकपदीभवनं समासः. अनेकस्य पदस्य एकपदीभवनं समासः. यदा अनेकानि पदानि सन्ति तानि स्वीकृत्य पदयोः संक्षेपणरूपेण वयं कुर्मः. तत्र समासे अर्थः प्राधान्यम् अस्ति. अग्रे सरामः. रामपुत्रः चित्रं लिखति. रामस्य पुत्रः चित्रं लिखति. तत्र रामपुत्रः इति एकं पदमस्ति. द्वितीये वाक्ये रामस्य पुत्रः इति अस्ति. अहम् अधः दत्तवती रामपुत्रः इस् इक्वल् टु रामस्य पुत्रः. इत्युक्ते किम्? अर्थं समानम्. किमर्थं रामपुत्रः रामस्य पुत्रः? यदा रामस्य पुत्रः इति पदद्वयम् अस्ति, किमर्थं भगिनी रामपुत्रः इति समासं किमर्थं कुर्मः इति सन्देहः भवेत्. किमर्थं? वयं मानवाः सर्वदा लाघवम् इच्छामः किल. वी लैक् आल् थिङ्ग्स् टु बि शार्ट् अण्ड् स्वीट्. अतः अत्र रामस्य पुत्रः इत्यत्र बहु दीर्घम् अस्ति, किन्तु रामपुत्रः इति संक्षिप्तम् अस्ति.
अतः समासं कुर्मः। रामपुत्रः चित्रं लिखति। अत्र समस्तपदरूपेण अहं लिखितवती, अतः सः प्रयोगः समस्तप्रयोगः। रामस्य पुत्रः इत्यत्र अहं पृथक् पृथक् लिखितवती। रामस्य इति एकं पदं, पुत्रः इति अपरं पदम्। यत्र पृथक् पृथक् लिखामः सः प्रयोगः व्यस्तप्रयोगः। रामपुत्रः इत्यत्र रामः पुत्रः इति द्वयोः अनयोः शब्दयोः एकपदीभवनम् अभवत्। अत्र पृथक् पृथक् रामस्य इति एकमासीत्, पुत्रः इति एकमासीत्, द्वयोः मिलित्वा समासं कृत्वा एकमेव पदम् अभवत्। तदेव अहं दत्तमस्ति अत्र। रामपुत्रः इति यत् पदं लब्धं तत् समस्तपदम्। बहूनां पदानां योजनेन यत् पदम् अन्ते लभ्यते तत् पदम् अस्ति समस्तपदम्। When you combine many words together and you'll get the final compound word which is called samastapadam. Tatra Ramaputrah ityatra Ramah iti purvapadam. Purvapadam ityukte kim? Samase purvatra drishyamanam va shruyamanam padam purvapadam. समासस्य यदा समासं पश्यामः अथवा समस्तपदं पश्यामः, आदौ यत् पदम् अस्ति तत् पदं पूर्वपदम्। पश्यतु, अत्र आदौ राम इत्येव अस्ति। आदौ अस्ति किल, प्रथमं पदम् अस्ति, प्रथमः भागः, अतः तत् पूर्वपदम्। पुत्रः, पुत्रः इति उत्तरत्र श्रूयमाणं पदम्। अन्ते यत् पदम् अस्ति तत् उत्तरपदम्। अग्रे रामस्य पुत्रः इति अस्ति, तस्य नाम अस्ति विग्रहवाक्यम् इति। किं विग्रहवाक्यम्? विग्रहवाक्यम् इत्युक्ते किम्? रामपुत्रः इति यदा पश्यामः, सामान्यतः वयं जानीमः सन् आफ् राम इति। तत्र कथं ज्ञायते? विवरणम् आवश्यकं। यदा एकं समस्तपदम् अस्ति तस्य विवरणम् आवश्यकम्, अर्थं ज्ञातुं विवरणम् आवश्यकं। विवरणं यत् पदं ददाति तदेव विग्रहवाक्यं। यत् वाक्यं समासस्य अर्थं बोधयति, विवरणं करोति, तत् विग्रहवाक्यम्। कोऽपि संशयाः सन्ति चेत् हस्तम् उन्नयन्तु। अनुराधा भगिनी। Ma'am, Uttarapadam is also called as Parapadam, right? सन्धि मध्ये तादृशं व्यवहारम् अस्ति, किन्तु समासे उत्तरपदम् इत्येव आधिक्येन प्रयुज्यते। Okay, Purvapadam plus Uttarapadam. Okay, thank you. धन्यवादः। शेखर महोदय। विवरणं ददाति इत्युक्ते it gives the meaning of that. That's what you are saying. तदेव अहम् उक्तवती। आम्, सत्यं। When you combine the words. Am I right? When you combine. धन्यवादः। अग्रे सरामः। विग्रहवाक्यं द्विधा। There are two types of विग्रहवाक्यं। प्रथमः स्वपदविग्रहः। स्वपदविग्रहः इत्युक्ते किम् इति ज्ञातुम् आदौ एकम् उदाहरणं स्वीकुर्मः। रामपुत्रः इति समस्तपदम्, रामस्य पुत्रः इति विग्रहवाक्यं। What does a विग्रहवाक्य do? It gives you the meaning of the compound word. समस्तपदस्य अर्थं बोधयति। तत्र रामपुत्र इति पदद्वयम् अस्ति समस्तपदे, विग्रहवाक्ये अपि पदद्वयम् अस्ति। ते पदे एव विग्रहवाक्ये अपि अस्ति, रामस्य पुत्रः इति। अतः यस्मिन् विग्रहवाक्ये समासे यत् यत् पदम् अस्ति तानि उपयुज्य यदा विग्रहवाक्यं भवति तत्
स्वपदविग्रहवाक्यम् इति वदामः। यस्मिन् विग्रहे समासे विद्यमानानि पदानि भवन्ति सः अस्वपदविग्रहः। You have two words, पदद्वयं रामपुत्र। विग्रहवाक्ये अपि राम अस्ति पुत्र अस्ति, अतः यस्मिन् विग्रहवाक्ये समस्तपदे विद्यमानानि पदानि उपयुज्य भवति तत् स्वपदविग्रहवाक्यम्। इदानीम् अस्वपदविग्रहः। अस्वपदविग्रहः इत्युक्ते किम्? उपकृष्णम् इति उदाहरणं स्वीकुर्मः। इदानीं कथं विग्रहवाक्यं लेखनीयं भगिनी इति प्रश्नं मास्तु, अग्रे तत्सर्वं सावधानं पठामः। उपकृष्णम् इति समस्तपदं, तस्य विग्रहवाक्यमस्ति कृष्णस्य समीपम्। तत्र पश्यतु, समस्तपदे उप इति पदमस्ति, कृष्ण इति पदमस्ति, किन्तु विग्रहवाक्ये कृष्ण इत्येव पदमस्ति, समीपम् इति नूतनं पदं विग्रहवाक्ये। अतः यस्मिन् विग्रहवाक्ये समस्तपदे विद्यमानानि पदानि विहाय अन्यपदम् उपयुज्य यदा विवरणं करोति सः अस्वपदविग्रहः। तत्र संशयं भवेत्, भगिनी अत्र कृष्ण इति अस्ति किल, किमर्थं स्वपदविग्रहः न इति। कृष्णम् इति अस्ति, किन्तु उप इति पदं, समीपम् इति पदं समस्तपदे नास्ति किल, कृष्ण इत्येव पदमस्ति। एकमपि पदं विग्रहवाक्ये यत् समस्तपदे नास्ति चेत् तदा अस्वपदविग्रहः एव। You may have the doubt that Krishna is there in Samastapadam, right, Bhagini? Why is it not Swapada Vigraha? This might be your doubt. But Samipam iti padam. Samipa is, the word Samipa is not there in the Samastapadam. So if you have one word that's not there in Samastapadam that is used in the Vigraha, then that Vigraha Vakyam becomes Aswapada Vigraha. Here that means Nutana Vakyam, Nutana Padam Agachati. धन्यवादः महोदय। तदेव अहम् उट्टङ्कनं कृतवती। अत्र उप इति पदं विग्रहे न दृश्यते, किन्तु समीपम् इति पदमेव दृश्यते। अग्रे सरामः वा? Am I right? It's a new word that is combined. That's why it is. I said yes, महोदय। धन्यवादः। सिम्रान् भगिनी, भगिनी वा महोदयः वा? Bhagini, I did not understand the previous upsarga, the Upakrishna. Can you explain again? Upakrishnam is the Samastapada. Okay. What two words do you have? Upa and Krishna. The Vigraha Vakya is Krishnasya Samipam. Samipam, Is Samipam there in Samastapadam? No. No. So, in Yasmin Vigraha Vakye Samastapade Vidyamanani Padani Vihaya Anyat Padam Upayujya Yada Vivaranam Dadati Saha Vigraha Aswapada Vigraha. That which is not present in the Samastapada, the words which are not present in the Samastapada, using them you try to explain the meaning of the Samastapada. So that sort of Vigraha Vakyam is called Aswapada Vigraha. Okay. Means Upa means, what is the meaning of Upa? अस्मिन् सन्दर्भे तत् मास्तु, अग्रे जानीमः। उप इत्युक्ते समीपमेव, तस्मिन् अर्थे एव तत्र उपयुक्तम् अस्ति, किन्तु अस्मिन् सन्दर्भे मास्तु। तत्र समीपम् इति पदं समस्तपदे अस्ति वा भगिनी? Upa. Okay. You don't have the direct word Samipa in your Samastapadam. So you're using some foreign word to explain the compound word. Okay. So where you explain it with a foreign word, that kind of Vigraha is called Aswapada Vigraha. Okay. Is it clear? Yes. Satya, धन्यवादः. Satya Bhagini.
In this Samastapada Swapada Vigraha इत्युक्ते स्वपदानि एव उपयोगं कुर्वन्ति. The word itself that meaning gives that meaning. No. Samaste Vidyamani, the words which are there in the compound word, only those words are used to explain the meaning of the compound word. आम् भगिनि. स्वपद विग्रहः. भगिनि भवत्याः शङ्का का? My doubt is अश्वपद विग्रहः. अश्व मतलब अन्य अस्य. तत्र चिन्तनं मास्तु, तदेव अवगच्छन्तु अस्मिन् सन्दर्भे. किमर्थम् अस्वपदविग्रहः अभवत् इत्युक्ते अन्य समासः अस्ति. न स्वपदविग्रहः अस्वपदविग्रहः इति भवति. अन्य समासः अस्ति, तस्य चिन्तनं मास्तु. दट् इस् आपोजिट् आफ् स्वपदविग्रहः इत्येव अवगच्छन्तु. आम् मन्ये. तदेव वा? धन्यवादः. अग्रे समासस्य विषये ज्ञातव्याः विषयाः केचन सन्ति. सुबन्तानामेव समासः. सुबन्तः इत्युक्ते किम्? यस्य अन्ते सुप्रत्ययः अस्ति सः सुबन्तः. व्याकरणे, संस्कृतव्याकरणे सुप्तिगन्तं पदम् इति सूत्रमस्ति. इत्युक्ते किम्? संस्कृते यत् किमपि पदं स्वीकुर्मः चेत् तद् सुबन्तः अथवा तिगन्तः भवेत्. अन्य किमपि न भवितुम् अर्हति. अव्ययानि अपि सुबन्ताः एव, किन्तु तस्य रूपं सर्वदा समानं भवति. त्रिषु लिङ्गेषु, सप्तविभक्तिषु, नाट् लिङ्गेषु, त्रिषु वचनेषु, त्रिषु लिङ्गेषु अपि च सप्तविभक्तिषु समानमेव भवति. किन्तु तानि अपि अव्ययानि अपि सुबन्ताः. सुबन्ताः के इति अव्ययानि इत्युक्ते माता अव्ययानि? महोदय, प्लीज म्यूट योurself. Do not interrupt in the middle. I have explained what is avyayani. Please do not interrupt. This is third time that you are doing, Mahoday. If you have a doubt, please raise your hand. I'll let you know. अस्तु महोदय, अस्तु क्षम्यतां महोदय. अव्ययानि इत्युक्ते किम्? यस्य रूपं परिवर्तनं न भवति. त्रिषु लिङ्गेषु अपि तस्य रूपं न परिवर्तनं भवति, सप्तविभक्तिषु अपि परिवर्तनं न भवति. तदेव अव्ययम्. किन्तु अव्ययानि अपि सुबन्ताः. सुबन्तानामेव समासः. वयं द्वयोः सुबन्तयोः मध्ये एव समासं कर्तुं शक्नुमः. प्रायेण तिङन्तानां समासः न भवति. तिङन्तः इत्युक्ते किम्? यस्य अन्ते तिङ् प्रत्ययः अस्ति सः तिङन्तः. तिङन्तः इत्युक्ते क्रियापदम्. क्रियापदयोर्मध्ये समासः भवितुं न अर्हति. सुबन्तयोर्मध्ये एव समासः भवितुम् अर्हति. अपि च प्रायेण सुबन्तेन सह तिङन्तस्यापि समासः न भवति. इदानीं रामः पठति इत्यत्र रामः इति सुबन्तः, पठति इति तिङन्तः. द्वयोर्मध्ये समासः भवितुं न अर्हति. इदानीं रामः पुत्रः, द्वयमपि सुबन्तः एव, अतः द्वयोर्मध्ये समासः भवितुम् अर्हति. इदानीम् एकं तिङन्तद्वयं स्वीकुर्मः. पठति लिखति इति तिङन्तद्वयम् अस्ति, क्रियापदं द्वयम् अस्ति. तयोर्मध्ये अपि समासः भवितुं न अर्हति. यत्र समासः भवितुम् अर्हति सुबन्तयोर्मध्ये एव समासः भवितुम् अर्हति. सामान्यतः द्वयोः सुबन्तयोः युगपत् समासः. इत्युक्ते किम्? एकम् उदाहरणं स्वीकुर्मः. रामपुत्रगृहं. तत्र पदत्रयम् अस्ति, रामपुत्रगृह इति. आदौ पदद्वयम् एव स्वीकुर्मः समासं कर्तुं. किमर्थं? द्वयोः सुबन्तयोः मध्ये एव समासः भवितुम् अर्हति. अतः आदौ अहं
राम अपि च पुत्र इति स्वीकरोमि. रामपुत्र इति यदा स्वीकुर्मः, रामपुत्रः इति समस्तपदं भवति, तस्य विग्रहं वाक्यं रामस्य पुत्रः. इदानीम् एकं समस्तपदमस्ति रामपुत्रः. इदानीं रामपुत्रः अपि च गृहम् इति पदद्वयं स्वीकृत्य समासं कुर्मः. तदा किं भवति? रामपुत्रगृहं. तस्य विग्रहमस्ति रामपुत्रस्य गृहम् इति. You can't simultaneously do samasas between more than two words. अत्र एकस्मिन् समासे पदद्वयमेव स्वीकुर्मः. पदद्वयं स्वीकृत्य एकं समस्तपदं भवति रामपुत्रः इति. अतः तदनन्तरं रामपुत्रः गृहम् इति स्वीकृत्य अपरं समस्तपदं कुर्मः, रामपुत्रगृहम्. युगपत् पदत्रयं स्वीकृत्य समासं कर्तुं सर्वदा न शक्नुमः. यदा समासः इति आगच्छति तदा सुबन्तानामेव समासः, अपि च पदद्वयमेव स्वीकुर्मः. पदद्वयं स्वीकृत्य एकं समस्तपदं कुर्मः, लब्धं समस्तपदं स्वीकृत्य अन्तिमपदं स्वीकृत्य तयोर्मध्ये पुनः समासं कुर्मः. देयर इज एन एक्सेप्शन, अपवादः. द्वन्द्वसमासः अस्ति, अग्रे पठामः. तत्र तु युगपत् समासः भवितुम् अर्हति, किन्तु अन्य समासेषु युगपत् simultaneously you cannot do the samasa between more words. You can only take two words at a time to do a samasa. स्पष्टं वा? अस्तु भगिनि. अस्तु, आं मन्ये. अग्रे गच्छामः. सुबन्तयोः परस्परान्वयः विद्यते चेदेव समासः. Randomly you take two subantas, that is padas, and you want to do samasa, and that's not possible. Kimartam? Tatra sambandhah आवश्यकः. तयोर्मध्ये तयोः पदयोः मध्ये सम्बन्धः आवश्यकः. तत्र राज्ञः पुत्रः. There's a relationship between Raja and the Putra. So राजपुत्रः इति समासः भवति. इदानीम् एकं उदाहरणं स्वीकुर्मः. भवति दर्शनं राज्ञः, पुत्रः चोरस्य धावति. तयोः पदयोः मध्ये कयोः पदयोः मध्ये समासः भवितुम् अर्हति इत्युक्ते अत्र राज्ञः अपि च दर्शनं. राज्ञः अपि च दर्शनं तयोर्मध्ये समासः भवितुम् अर्हति. पुत्रः चोरस्य, तयोर्मध्ये परस्परान्वयः अस्ति, सम्बन्धः अस्ति. किन्तु राज्ञः पुत्रः इति एतयोः पदयोः मध्ये परस्परान्वयः न. किमर्थम् इति अग्रे अवगच्छामः. तत्र अन्वयः कथं भवति इत्युक्ते भवति राज्ञः दर्शनं भवति, चोरस्य पुत्रः धावति. What does that mean? As soon as the king is seen, the son of the thief flees. अतः अत्र दर्शनम् इति पदम् is related to राज्ञः. पुत्रः इति पदं चोरस्य इति पदेन सह सम्बन्धः अस्ति. किन्तु राज्ञः पुत्रः तयोर्मध्ये सम्बन्धः नास्ति. अतः राज्ञः दर्शनम् इति तयोर्मध्ये सम्बन्धः अस्ति इति कारणेन राजदर्शनम् इति भवति. चोरस्य पुत्रः तयोर्मध्ये सम्बन्धः अस्ति, अतः चोरपुत्रः इति भवति. यदा वयं राज्ञपुत्रः इति समस्तपदं कुर्मः तदा किं भवति? चोरस्य दर्शनं भवति, राजपुत्रः धावति. Does it make sense when you have a sentence saying as soon as the thief is seen, the son of the king flees? No, right? Yes.
अतः राज्ञः always goes with darshanam. चोरस्य इति पदं पुत्रः इति पदेन एव समासः भवति, किन्तु राज्ञः पुत्रः इति तयोर्मध्ये समासः न भवति। तत्र वयं ईदृशं चिन्तनं कुर्मः। That son of the king is not very brave enough. As soon as he sees the thief, he runs. If that is the context, tada etat sadhu bhavati, because he is not very brave. सः शूरः न, अतः चोरं दृष्ट्वा सः धावति, किन्तु अत्र अस्मिन् प्रसङ्गे सः शूरः, राज्ञः पुत्रः शूरः अस्ति, अतः तत्र राजदर्शनं भवति, चोरपुत्रः धावति इत्येव उचितं भवति। अतः राज्ञः इति पदं दर्शनम् इति पदेन समासं समस्यते, चोर इति पदं पुत्र इति पदेन समस्यते, किन्तु राज्ञपुत्र तयोर्मध्ये समासः न। स्पष्टं वा? शङ्काः सन्ति चेत् हस्तम् उन्नयन्तु। प्लीज रेज योर हैंड्स इफ यू हैव एनी डाउट्स। विश्वनाथ महोदय। One doubt about that word yugapat. What is the meaning? Yugapat. How is it used? If you can just explain that. Yugapat is simultaneously. द्वयोः सुबन्तयोः युगपत् समासः. I have taken 2 and 2, and they can be simultaneously have the words getting compounded. धन्यवाद. Nagraj Mahodaya. Yugapat can also be said as samana samaye. Simultaneously. Yeah, samana samaye. With your that permission, also can be used. Yeah, I want to share one small information. Is it okay? What information, Mahodaya? Let it not be out of the topic. Yeah, it's the same topic, relevant to the topic only. The difference between sandhi and samasaha. That will be covered later in this class. Okay, please. Dhanyavadah. Usha Bhagini. Is Yugapat an avyaya? Yugapat is avyaya. If Okay, I'm not wrong, it's thank avyaya. I'll get back to you. Okay, thank you. Astu, agre saramah. समासे अर्थः प्रधानः. अहं तदेव उक्तवती किल, आदौ अर्थम् अनुसृत्य एव समासं करणीयं. समासे अर्थः प्रधानः. तत् कथं? प्रसङ्गं विज्ञाय एव विग्रहवाक्यं वक्तव्यम्. Knowing the context, only you can do the समस्तपदं, that is samasa. तत् स्पष्टीकर्तुम् एकम् उदाहरणं स्वीकृतवती अत्र. अहं च त्वं च राजेन्द्रः लोकनाथौ उभौ अपि. बहुव्रीहिरहं राजन् षष्ठी तत्पुरुषो भवान्. तत्र अहं च त्वं च राजेन्द्रः लोकनाथौ उभौ अपि इति सन्धिं विभज्य अहम् उक्तवती. बहुव्रीहिः अहं राजन् षष्ठी तत्पुरुषः भवान्. बहुव्रीहिः इति एकः समासः, षष्ठी तत्पुरुषः इति अपरः समासः. इत्युक्ते किम् इति इदानीं प्रश्नं मास्तु, अग्रे गत्वा वयं सर्वं पठामः. इदानीं यत् वदामि तत् अवगन्तुं प्रयासं करोतु. बहुव्रीहि मध्ये विग्रहवाक्यं भवति लोकः नाथः यस्य सः. For whom the whole world is Lord. That means the one who is dependent on the whole world. You can take it as bhikshukah athava anathah. You can take it as beggar or a orphan. Idanim bhikshukah lokam ashritya jivat. He is dependent on the people living in the world. Idanim shashti tatpurushah. Lokasya natah. Lokasya natah. The lord of the world is Raja, king. Pashyatu atra prasangadvayam asti atra. When it is referred to as for whom the loka, the world is lord, it means bhikshuka. But when it means the lord of the
world, it means Raja. But you have the same two words, Loka and Nata. But because of the Vigraha Vakyam, the Sandarbha is changing, the context is changing, and so the Vigraha Vakya is changing, and hence the meaning of the Samasta Pada itself is changing. Prasangam ashritya tatra Vigrahavakyam bhinnam bhavati. Yada Vigrahavakyam bhinnam bhavati, Samastapadasya arthameva bhinnam bhavati. Spashtam va? Sandeha santi chet pruchantu. No doubt. When there are no doubts, there are two possibilities. One is that you have understood everything. The other is you have not understood anything. What should I assume? You have understood everything. Avagatam manye. Avagatam manye. Dhanyavadha. Uma Bhagini. Avagatam. Yes, Mata. Sarve mute bhavantu. Uma Bhagini, prashnah asti va? Can you repeat once again, madam? No, Bhagini. Nasti, Bhagini. Avagati. Simran Bhagini. Can you explain once again? Samastapada means Lokanatah iti Samastapadam asti. Astu va? What does a Vigraha Vakyam do? Vigraha Vakyam ityukte kim? Samastapadasya artham vadati. Kila? When the artha, the Vigraha Vakyam is one to whom whole world is Lord. That means he is dependent on the whole world. Yes. In this context, it's a beggar or an orphan. Okay. When it is Lokasya Nataha, the Lord of the world. Who is the Lord of the world? King. You can tell king. Kintu atra Vigrahavakyam bhinnam asti. Yada Vigrahavakyam bhinnam asti, Samastapadasya artham bhinnam bhavati, kila? Okay. In the context where you tell he is dependent on the whole world, there you tell Lokanataha. Okay. In other context where you tell the Lord of the world, there also the Samastapada is Lokanata. How do you know? How do you know the meaning? It's only based on the context. Prasangam ashritya eva gnatum shaknumaha. Sandarbam. Sandarbam pashyama. Spashtam va? Spashtam. Okay. Dhanyavad. Dhanyavad. V. Murli Mahodaya. Namaste. What is the meaning of this sentence, madam? Aham cha toncha rajendraha lokanata ubhapi. Vayam purvam eva aditavantaha chatushlokkan madhye. Aham cha tvam cha rajendraha lokanataha ubhau api. What does that mean? Aham cha tvam cha. I and you. Rajendraha. It refers to the king. Lokanataha ubhau api. We both are Lokanathas is what the beggar tells. Okay. Ataha saha spashti karoti. Bahuvrihi aham. I am Bahuvrihi. What does Bahuvrihi mean? That he is a beggar. Okay. It means that he is dependent on the whole world. Rajan Tatpurushaha Bhavan. You being the king, you are the Tatpurushaha. Why Tatpurushaha? Tatpurusha says Lokasya Nataha. What does that mean? The Lord of the king. The meaning differs in both the samasas, right? Got it. That means Vigraha Vakya differs. Yes. Ataha saha vadati, both you and me are Lokanathas, while I am Bahuvrihi and you are Tatpurusha, Shashti Tatpurusha. So when he tells that, the Panditas understand what he meant. Samasaha prasangam ashritya eva gnatum shaknumaha. Because he said he's Bahuvrihi, they got to know why he meant both of them as Lokanath.
स्पष्टं वा Thank you. महोदय? Spashtam. Thank you. धन्यवादः। अग्रे सरामः वा? पद्मावती भगिनी म्यूट् भवतु। प्रश्नः अस्ति चेत् पृच्छतु अथवा म्यूट् भवतु। षष्टित् पुरुषो भवान् इत्युक्ते षष्ठी तत्पुरुषः इति समासस्य नाम इति पूर्वम् उक्तवती मया। तत् कथं तत्सर्वम् अग्रे पश्यामः। अस्मिन् सन्दर्भे यदा तत् षष्ठी तत्पुरुषसमासः भवति समस्तपदस्य अर्थं भवति लोकस्य नाथः इति। लोकनाथः इति समस्तपदस्य अर्थं लोकस्य नाथः इति, which means the lord of the king. So it's referring to a king. When it is bahuvrihi, the meaning of the samastapada is lokah natah yasya saha, one to whom whole world is lord. That is, it means he is dependent on the whole world. So it indicates a bhikshuka. Astu, धन्यवादः। अनुराधा भगिनी। Ma'am, bahuvrihi meanings. भगिनी तदेव अहम् उक्तवती किल। बहुव्रीहिः इत्युक्ते एकस्य समासस्य नाम. It is a type of samasa. Please don't bother about it. That's why I put it in the first place. Do not bother. I'm sorry. It's okay. Do not bother. If I अस्मिन् स्तरे सर्वम् अहं वदामि चेत् किमपि मस्तके न गच्छति। अतः बहुव्रीहि इति एकं समासः, षष्ठी तत्पुरुषः इति अपरः समासः इत्येव ज्ञायतु। मुरली महोदय, इतोपि किमपि प्रष्टव्यं वा? न। अस्तु, अग्रे सरामः। कथं ज्ञायते समासः वा न वा इति। यदा एकं पदं पश्यामः तत्र समासः जातः वा न वा इति कथं वयं जानीमः? इदानीं पश्यतु, रामपुत्रः इत्येव उदाहरणं स्वीकरोतु। तत्र पदद्वयम् अस्ति। पूर्वपदस्य विभक्तिः दृश्यते वा? न। पूर्वपदस्य विभक्तिः न दृश्यते, किन्तु उत्तरपदस्य एव विभक्तिः दृश्यते। यत्र यस्मिन् पदे पूर्वपदस्य अथवा प्रथमकाण्डस्य विभक्तिः न दृश्यते तत्र समासः अभवत् इति ज्ञातुं शक्नुमः। This is only a tip or an easy method to identify whether it is a samasa or not. अग्रे सरामः। समासः सन्धिः इत्येतयोः कः भेदः? समासः इत्यत्र पदानां योजनं भवति, किन्तु सन्धिः मध्ये वर्णानां योजनं। यदा गुणसन्धिं कुर्मः अ योग इ इस् ए, तत्र वर्णानां योजनं। किन्तु अत्र रामपुत्रः, रामस्य पुत्रः इत्यत्र राम इति एकं पदं, पुत्र इति अपरं पदं, तयोः योजनं भवति। अत्र पदानां योजनं समासे, सन्धि मध्ये वर्णानां योजनम्। इदानीम् एकम् उदाहरणं स्वीकुर्मः। कार्यालयः इति समासः, सन्धि मध्ये कार्यस्यालयः इति। कार्यालयः इति पदस्य अर्थं सूचयितुं विग्रहवाक्यम् अस्ति कार्यस्य आलयः। अत्र पदद्वयम् अस्ति, कार्य इति एकं पदम्, आलय इति अपरं पदम्। तयोः पदयोः प्रातिपदिकरूपम् अहम् अत्र लिखितवती, कार्य आलय। तत्र सन्धेः प्रसङ्गः अस्ति, सवर्णदीर्घसन्धेः, अतः सन्धिं कृत्वा कार्यालयः इति भवति। इदानीं भगिनी, तत्र सन्धिः एव अस्ति किल, कुत्र अस्ति समासः इति न प्रष्टव्यम्। यत्र समासानन्तरं सन्धेः अवकाशः अस्ति चेत् सर्वदा सर्वथा निश्चयेन सन्धिः करणीयमेव। तत्र सन्धिः अस्ति, किन्तु ततः पूर्वं समासः आसीत्, तस्मिन् प्रसङ्गे सन्धेः अवकाशः अस्ति, अतः सन्धिं कृतवन्तः अत्र। इदानीं सन्धिं प्रति गच्छामः। कार्यस्यालयः विभज्य यदा लिखामः कार्यस्य आलयः, तयोर्मध्ये सवर्णदीर्घः सन्धिः अभवत्।
इदानीम् अहं कार्यालयं गच्छामि, अहं कार्यस्य आलयं गच्छामि। द्वयोः वाक्ययोः अर्थं समानं, किन्तु अत्र समस्तपदम् उपयुज्य वाक्यम् अस्ति, अत्र समस्तपदं नास्ति, किन्तु कार्यस्य इति एकं पदम्, आलयः इति अपरं पदं, तयोर्मध्ये सन्धिः अभवत् and it has become कार्यालयम्. And this is not a compound word. Why it is not a compound word? You are able to see the vibhakti sya. So this cannot be a compound word because पूर्वपदस्य विभक्तिः न दृश्यते, अत्र तु न दृश्यते एव, अतः एषः समासः, एषः सन्धिः। तत्र इदानीं यु हेव् कार्यालयम्, पृथक् लेखितुं न शक्नुमः। यु कांट राइट कार्य and leave a gap and write layam, or you can't do it karya, give a gap and write alayam. This is wrong because यतः पदद्वयं मिलित्वा एकं समस्तपदम् अभवत्, तत् एकं पदं. Now you have a word called Ramah and Putraha. Will you split this word as Rama, Ra and Maha? No, right? In the same way, you cannot split the Samastapada Ramaputra into Rama separately and Putraha separately. किन्तु सन्धि मध्ये पृथक् लेखनं शक्यते किल? सन्धिः अस्माकं विवक्षा, किन्तु समासे सन्धेः प्रसङ्गः अस्ति चेत् करणीयमेव, किन्तु वाक्ये सन्धिः अस्माकं विवक्षा. If you wish, you can do sandhi in a sentence, otherwise you can leave. But in samasa, if you have a condition wherein you can do samasa, it is must that you should do sandhi in a samasa. Now, in a sentence, karyasya alayam, you can write it this way, splitting it, or you can write it karyasya alayam also. But you cannot split a samasta padam because it itself is a word which has two words, right? But that itself, that samasta pada itself is a single entity which cannot be splitted. तत्र समासे क्रमः निश्चितः. You have कार्यालयः. You cannot interchange पूर्वपद and उत्तरपद. You cannot write आलय कार्यः. This is wrong. किन्तु सन्धि मध्ये वयं जानीमः किल, संस्कृते पदानि इतस्ततः भवितुम् अर्हति. If I tell aham karyasya alayam gacchami, it means that you are going to office. Aham alayam karyasya gacchami, that also makes sense. You can interchange the sequence. Kramaha parivartitum vayam yatra sandehe avakashah asti tatra parivartitum shaknumah. पदस्य क्रमः परिवर्तितुं शक्नुमः, किन्तु समासे न शक्नुमः. मध्ये अन्यपदानां योजनं न करणीयं. यत्र समासः अभवत् तत्र मध्ये अन्यपदस्य योजनं न योजितुं शक्नुमः. You have कार्य आलयः and you cannot add in between the purvapada and uttarapada. Something else you cannot add. Karya asti alayah is wrong. It's always कार्यालयः अस्ति इत्येव लेखनीयम्. तयोः पदयोः मध्ये नूतनं पदं न योजितुं शक्नुमः. किन्तु इदानीम् अहं पूर्वमेव उक्तवती किल, इतस्ततः पदानि भवितुम् अर्हति. I can tell अहं कार्यस्य आलयं गच्छामि, गच्छामि कार्यस्य आलयः, तादृशं वयम् इतस्ततः कर्तुं शक्नुमः. अतः अत्र सन्देहे अवकाशः अस्ति तयोर्मध्ये. You can have a other word in between, but in samasas you cannot have a word in the samastapadam. You cannot add, you cannot split it and add something else.
You can only write a word after the whole Samastapada. Karyalayah asti. Ityeva sadhu. Astu. Pramod Mahodaya. Namaste. So when we do Karyalaya, I remember that we did a Sandhi split in Parichay. Karya. Yeah. So is Mahodaya, that right? tatra kim abhavat ityukte, they had given you the Pratipadika form of Karya. So there you have Sandhi. But before that, you had done a Samasa that was not told to you earlier. Understood. But what I'm asking is, now that we have crossed this stage of Samasa, is it wrong to do a split, Sandhi split of Karyalaya? See, I'll tell you. You have Karyalayah. Astu va? In the same meaning, you can use Karyasya Alayah. No, understood. I know that in... One second. Now, how do you split? Say, how can you split Ramaha iti padam? Can you split? Will you write it as Ra and Maha? No, we will not. No. In the same way, you cannot split Karya and Alayah. You can just write it as Karyasya Alayah. You can give its meaning as Karyasya Alayah. That's what I thought. Yeah, that's what I thought. So hence I'm saying that if in a technical sense, in the grammar sense, if somebody is trying to split Karyalaya as Karya plus Alay, that seems to be wrong. Yeah. You can write it as Karya se Alayah, but technically it cannot be split into Karya plus Alaya. That's what I wanted to ask. There you can split only the Sandhi and not Samasa. Please try to understand. There's a saying that you cannot ask a question whether you have, when Samasa is done and you do a Sandhi, you can't ask whether this is Samasa or Sandhi. Both have happened. First, there is a Prasanga for Samasa and you have favorable conditions for Sandhi, and it's must that you should do the Sandhi there. Understood. Thank you. So once the new Pratikpadikam is found, Karyalaya is new Pratikpadikam. You cannot split it. Then you cannot split. So it's wrong to split from that point of view. So all right. Thank you, Bhagini. Lalita Bhagini. Bhagini, namaste. Bhavati Purvam Uktavati Kalu, difference, how to differentiate between Samasta Padam and the normal Padam. Can you repeat that, please? Pashyatu atra Ramaputraha iti Samastapadam. Astu va? Katam gnayate etat Samastapadam iti. Pashyatu, yada vayam Ramaputraha iti padam pashyamah gnayate yet padadvayam asti iti bhavati gnatavati va? Rama iti ekam padam asti, putra iti aparam padam asti. Rama iti purvapadam. Kila? Putra iti uttarapadam. My question is, can you see the vibhakti of the Purvapadam? Ramasya Putraha. No. Please watch only this word. This is the compound word. Can you see the vibhakti of Rama? No, it is understood, but it is not seen. No, I am not telling what you understood. What are you seeing? Only Ramasya Putraha is the meaning of the Samastapada. I am not interested in the meaning. Okay. As soon as you see the Samastapada, you get to know the Purva Padas Vibhakti is not seen. Only the Uttara Padas Vibhakti is seen. But come to this Karyasya Alayah. And I write it as Karyasya Alayah. Here, can it be named as Samastapadam? No. Why? You are able to see the Purva Padas Vibhakti, right? Vibhakti, yes. That's how you differentiate. Okay, Bhagini. Dhanyavadaha, Bhagini. Spashtam iti manye. Amat, Bhagini. Idanim avagatam. Dhanyavadaha, Bhagini. Bhagini, one thing I want to ask, Granthale and Chikitsalaya, they will also go in same way, Karyalaya? Yeah. Okay, thank you. Uttam. Dhanyavadaha. Spashtam iti manye agre saramaha. Astu.
Saha idanim ekanimishan. Let me erase. Samastapadanam nirmanam katam kurumaha. This is the basic stage. So let us follow some basic rules. Sopanani avagatya vayam samastapadasya nirmanam kurumaha. Saha karyasya alayam gatavan iti asti. Tatra padadvayam नीलवर्णेन उत्टङ्कनं कृतं मया. तयोर्मध्ये समासः भवितुम् अर्हति. किमर्थं? कार्य इति सुबन्तं वा? आम्, सः सुबन्तः. आलयः इति पदम्, आलय इति पदं सुबन्तं वा? आम्. तत्र द्वयोः सुबन्तयोः प्रातिपदिकम् आदौ स्वीकरणीयम्. कार्यस्य इत्यस्य प्रातिपदिकम् आदौ. प्रातिपदिकम् इत्युक्ते किम्? कोऽपि वक्तुं शक्नोति वा? प्रातिपदिकम् इत्युक्ते किम्? हस्तमुन्नयतु. धातु. It's a root of the namapadam. सर्वे म्यूट् भवन्तु. धातु इत्युक्ते क्रियापदस्य मूलरूपं. The root word of the verb is dhatu. किन्तु प्रातिपदिकम् इत्युक्ते नामपदस्य वा सुबन्तस्य मूलरूपं. The root word, root of the noun is प्रातिपदिकम्. कार्यस्य इत्यस्य प्रातिपदिकम् अस्ति कार्य. आलयम् इत्यस्य प्रातिपदिकम् अस्ति आलय. आदौ किं करणीयम्? द्वयोः पदयोः प्रातिपदिकं लेखनीयम्. तदनन्तरं तयोर्मध्ये सन्धेः अवकाशः अस्ति वा इति द्रष्टव्यम्. सन्धेः अवकाशः अस्ति, अतः सन्धिः करणीयः. कार्य प्लस् आलय कार्यालय इति सवर्णदीर्घसन्धिः भवति. अयोग आ भवति, अतः कार्यालय इति सवर्णदीर्घः सन्धिः. प्राप्तेन समस्तपदेन सह विभक्तिः योजनीया. समस्तपदं प्राप्तम् इदानीं, तस्य कृते विभक्तिं योजनीयम्. सुप् इस् द मूल रूप of the vibhakti. So you add a vibhakti. In this context, karyasya alayam ityatra आलयम् इति द्वितीया विभक्त्याम् अस्ति, अतः द्वितीया विभक्तिं योज्य कार्यालयम् इति भवति. अहं पुनः सोपानानि वदामि. आदौ पदद्वयस्य प्रातिपदिकं लिखतु. कार्य आलय. तयोर्मध्ये सन्धेः अवकाशः अस्ति वा इति पश्यतु. अस्ति चेत् सन्धिं करोतु, नास्ति चेत् तदेव तथा एव लिखतु. यत् पदं लभ्यते तेन सह विभक्तिं योजयतु. Here the vibhakti intended is dvitiya vibhakti, and so we have added a dvitiya vibhakti and it becomes karyalayam. So first take the root of both the nouns, then see if there is a favoring condition for the sandhi to happen. If yes, do the sandhi. If not, write it as it is, and you would have got the pratipadika form of the noun. So you have to add a vibhakti. What vibhakti you should add is got to known from the sentence. Here it intends to have dvitiya vibhakti, and so you add a dvitiya vibhakti and it becomes karyalayam. Vishwanath Mahodaya. When we join two words from two different lingas, the resultant padam will always take the linga of the uttara padam? As of now, keep it that way. Yeah, it will take the linga of the uttara padam. Oh. You're saying as of now, that means later on in case some changes are there, you will tell us at that time. Yeah. Now let us not go into very deep. Now, as Mahodaya said, uttara padam ashritya lingam bhavati samasta padasya. Bahu uttama. Dhanyawad. Anuradha Bhagini. It means we have to solve the sandhi also in samasa. That's what I repeatedly told you, right? Okay. When you are doing samasa and there's No, a I just wanted to know whether sandhi plus vibhakti we have to find out in samasa. It's not finding out, Bhagini. This is the way
when you have two separate words, how do you do samasa is what I told. No, but I am asking in exam point of view whether we have to do it sandhi plus Agini this thing. idanim परीक्षायाः चिन्तनं मास्तु. Okay. एषः प्रथमः दिनः किल, प्रथमं दिनं किमर्थं परीक्षायाः चिन्तनं करोति? आदौ विषयस्य अवगमनस्य कृते प्राधान्यं ददातु इति मम प्रार्थना. Okay. Knowledge ज्ञातुं शक्नोमि, ज्ञातुं. मृदुला भगिनी. Yes, ma'am. Depending on the context, we can have karyalayasya also, no, ma'am? What? While attached. Karyalayam, you said Dvitiya Vibhakti. Yeah. Depending on the context, we can also fix what you call karyalayasya. इदानीं कार्यस्य आलयस्य पेटिका इति पश्यतु. Now you can do samasa between these two words. So what does it become? Karya, pratipadika of karya says karya, आलयस्य प्रातिपदिकम् आलय. सन्देहे अवकाशः अस्ति, अतः कार्यालय इति प्रातिपदिकरूपं भवति. अत्र किं विवक्षितं? षष्ठी विभक्ति विवक्षितम्, अतः षष्ठी विभक्तिं योज्य कार्यालयस्य इति भवति. स्पष्टं वा? Thank you. धन्यवादः. धन्यवादः. इतोपि प्रश्नाः सन्ति वा? अग्रे सरामः वा? अग्रे गच्छामि माता. धन्यवादः. पठितुं कोऽपि इच्छति चेत् हस्तम् उन्नयन्तु. If any one of you loves reading, can raise your hand. Satya Bhagini. देशस्य सेवा. Satya Bhagini. भवती पठतु. जनानाम् ईश्वरः दिलीपः नन्दिन्या साकं वनम् अगच्छत्. What is the meaning of the sentence? अर्थः कः? वाक्यस्य अर्थः कः? जनानाम् ईश्वरः दिलीपः. जनानां the lord of the lord of जनाः जनानां लॉर्ड दिलीपः महाराजः. दिलीप महाराजः. दिलीपः महाराजः नन्दिन्या साकं with along with Nandini goes went to the forest. Okay. इदानीम् अहं नीलवर्णेन यत् उट्टङ्कनं कृतवती तयोर्मध्ये समासः भवति. इदानीं प्रातिपदिकं स्वीकरोतु. जनानां प्रातिपदिकं किं? बहुवचनं जन. अहं भवती यत् वदति तद् लिखन्ती अस्मि. ईश्वरः इत्यत्र प्रातिपदिकं किम्? ईश्वर. तयोर्मध्ये सन्देहे अवकाशः अस्ति वा? Is there a possibility of sandhi here? Sandhi no, because योग ई अस्ति. कः सन्धिः भवितुमर्हति? जनानां जना प्लस् ईश्वरः जनेश्वरः. जनेश्वर इति भवति. गुणसन्धि जनेश्वर. इदानीं कः विभक्तिः विवक्षितः? What विभक्ति is intended here? प्रथमा विभक्ति. अतः विभक्तिं योजयित्वा जनेश्वरः. उत्तमं भगिनि. धन्यवादः. अग्रे भामा सुब्रह्मण्यन् भगिनी. नमस्ते भगिनी. देशस्य सेवा. आदौ प्रातिपदिकं वदतु. देश प्रातिपदिकं. देश सेवा उत्तरपदम्.
प्रातिपदिकं किम्? सेवा सेवा एव सत्यं। तयोर्मध्ये सन्देहः अवकाशः अस्ति वा भगिनि? अस्ति। प्लस् कः ये सन्धिः भवति? एव सन्धि नास्ति, सन्धि नास्ति, सन्धि नास्ति, अतः नास्ति। देशसेवा इति भवति. बिकास् इट्स् इन् प्रथमा विभक्ति इट् रिमेन्स् एस् देशसेवा. देशसेवा स्त्रीलिङ्गं. स्त्रीलिङ्गं देशयोगसेवा आदौ प्रातिपदिकं स्वीकृत्य देशयोगसेवा इति लिखितवन्तः. तदनन्तरं सन्देहे अवकाशः अस्ति वा इति दृष्टवन्तः, नास्ति. अतः तद्रूपमेव लिखित्वा विभक्तिं योजयित्वा देशसेवा इति अभवत्. अस्तु विश्वनाथ महोदय, धन्यवादः. विश्वनाथ महोदय. Mani, it's not for this. The previous slide, आलयस्य कार्यः कार्यस्य आलयस्य पेटिका इति लिखितवती. पेटिका. If I take आलयस्य कार्यस्य अधिकारी, कार्यस्य आलयस्य अधिकारी, in that case both ways it will be possible, isn't it? कार्यालयस्य अधिकारी, आलयकार्यस्य अधिकारी. How does alaya karya? No. Does it make sense, Mahodaya? Alaya karya. What meaning will you give it? That is what Vigraha Vakyam will you write? For Karyalayaha, you have the meaning as Karyasya Alayaha. Very nice question. Good that you asked. Alayasya karyam, alaya karyam. Alaya karyasya adhikari. Okay. That way you are alaya karyasya adhikari, alaya karya adhikari. You are meaning that the work of the house or office. Or office, temple, whatever. Say you are taking alaya as house, then you can take alayasya karyam. You can take. Alayasya karyam. It means tasya adhikari, alayasya karyasya, alaya karyasya adhikari. You can do it that way. Yeah, you can do it that way. That's why I told. Prasangam pramukhyamatra. Context is very important. When you when you're intending an office, you cannot write alaya karya, right? When you are intending to tell office, you should always do it as karyalaya. The samasta pada should be always karyalaya, and it cannot be alaya karya. Alaya karya means, what does that become? The work of the house or office. Of the house. Spashtam va? Padma Priya Bhagini. Bhavati पूर्वस्मिन् स्तरे आसीत् किल? अहम् आगतवती भगिनी, परन्तु अहं परीक्षां न लिखितवती. अस्तु अस्तु. विष्णोः भक्तः. विष्णोः भक्तः. विष्णु इति प्रातिपदिकं, भक्त इति प्रातिपदिकं. द्वयोर्मध्ये सन्देहे अवकाशः अस्ति वा भगिनि? नास्ति. अतः विष्णु भक्त इति भवति. तदनन्तरं प्रथमा विभक्त्याः विवक्षा अस्ति, अतः विष्णुभक्तः इति भवति. धन्यवादः. इदानीं टैप्स् आफ् समासः. समासस्य प्रभेदाः. अहं नामानि एव अत्र वदामि, एकमेकं स्वीकृत्य अग्रे पठामः. समासः, तस्य प्रभेदाः सन्ति. तत्पुरुषसमासः, द्वन्द्वसमासः, बहुव्रीहिसमासः, अव्ययीभावसमासः इति. अतः अभ्यासः मया दत्तः. तानि सर्वाणि अपि उदाहरणरूपेण सोपानानि उपयुज्य step wise please try solving these examples. For example, नद्याः तीरम्. आदौ प्रातिपदिकं स्वीकरोतु. नदी तीर. तयोर्मध्ये सन्देहे अवकाशः नास्ति, अतः नदी तीर इत्येव भवति. तत्र प्रथमा विभक्त्याम् अस्ति इति कारणेन प्रथमा विभक्तिं योजयित्वा नदी तीरम् इति भवति. तादृशं write 3 steps and solve all these examples. Idanim gane madhye, in the group,
The coordinator has posted the Abhyasa. Are you giving the answers also? The PDF? No, I'll not give it. When I give it, you people do not solve it. Ante aham At least dasyami. we will know, sir. We will know whether it's right or wrong. That's why. Ante aham dasyami. Astu. Let us do the Abhyasa. The first Abhyasa, Adaha datte rashau samasta padani asamasta padani cha santi, tani prutakritya vadatu. What is asked here is, you should identify which is samastapada and which is not samastapada. Those who are interested in telling the answers can raise your hands. I'll call out your names. Only the old people, the ones who have answered, are raising their hands. And what is the strength of the class today? It's around 96 or 97. And only few are answering. Okay. Let me go with the new ones. Krishnan Venkataraman. Mahodaya. Aham pruchami. Samastapadam va asamastapadam va ityeva vaktavyam. Arthalabha. Arthalabha. Samastapadameva. Samastapadameva. Kimartam purvapadasya vibhakti na drishyate atra. Vibhakti na drishyate. Aparam api vadatu udyogah. Udyogah na samastapadam. Asamastapadam. It's not na samastapadam, it is asamastapadam. Asamastapadam. Anyatavi. Varanveshanam. Varanveshanam. Samastapadameva. Bahuttamam. Dhanyavadah. Rajani Bagini. Pitrubhaktihi. Rajani Bagini asti va? Asti. Samastapadam. Samastapadam. Nadi Pravaha. Rajani Bagini eva vadatu. Nadi Pravaha. Samastapadam. Desha Seva. Samastapadam. Bahuttamam. Dhanyavadah. Shri Bhargavi Bagini. Nava Padmavati Bagini. Astu. Yet Nama mama krite drishyate tadeva ahutavati. Bhavati parivartanam karotu. Shuddhata. Shuddhata. Asamastapadam. Bahuttamam. Vashishtashramah. Vashishtashramah. Samastapadam. Ganga Yamune. Samastapadam. Bahuttamam. Dhanyavadah Bhagini. Dhanyavadah. Rajyashri Ganeshan Bhagini. Vrikshaha. Asamastapadam. Vidya. Asamastapadam. Gamanam. Asamastapadam. Padmakaraha. Samastapadam. Bahuttamam. Dhanyavadah. Dhanyavadah. Shubha Shankar Bhagini. Bhagini. Suchana. Asamastapadam. Shayya. Asamastapadam. Krishna Phalakam. Samastapadam. Bahuttamam. Dhanyavadah Bhagini. Deepa Kumar Bhagini. Astu Bhagini. Shila Pratima. Samastapadam. Padam. Asamastapadam. Janaha. Asamastapadam. Dharmaha. Asamastapadam. Bahuttamam. Dhanyavadah Bhagini. Dhanyavadah. Vijaya Lakshmi Bhagini. I'll go to the next abhyasa, agrima abhyasam kurumaha. Adastana shloke sthitani samasta padani chinata. You should have to choose the samasta pada in the shloka. I'll read out one sentence. Aham ekam vakyam, ekam padam patami. Tatra samasta padam asti va iti pashyatu. Asti chet kim samasta padam ityapi vadatu. Jayatu jayatu devo devaki nandanoyam. What is the samasta padam here? Jayatu Jayatu Devo devaki nandano ayam.
or देवकी नन्दनं देवकी नन्दनं समस्तपदम् देवकी नन्दनः समस्तपदम्. अग्रे अपि वदतु. जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः. I'll repeat the sentence. How many Vijayalakshmi Bhaginis are there? Kati Vijayalakshmi Bhaginyah santi अस्मिन् अस्यां कक्षायां. Vijayalakshmi Bhagini eva vadati. Jayatu jayatu Krishno वृष्णिवंशप्रदीपः. वृष्णिवंशप्रदीपः समस्तपदम्. बहु उत्तमं भगिनि, धन्यवादः. कृष्णप्रिया चक्रवर्ती. नमस्ते मान्ये. Namaste भगिनि. I'll read out the sentence. Jayatu jayatu meghashyamah komalango. जयतु मेघश्यामलः. श्यामलः, क्षम्यतां, श्यामलः कोमलांगो. श्यामलः. अन्यत् अपि अस्ति. जयतु जयतु मेघश्यामलः कोमलांगः. कोमलांगः अपि समस्तपदम् अस्ति. समस्तपदमेव. कोमलांगः अपि समस्तपदं. कोमल इति एकं पदम्, अङ्ग इति अपरं पदम्. अतः अत्र समस्तपदमेव. अन्य पादमपि पठामि. वदतु. जयतु जयतु पृथ्वीभारनाशो मुकुन्दः. पृथ्वीभारनाशो मुकुन्द. पृथ्वीभारनाशो समस्तपदम् अस्ति. You should tell पृथ्वीभारनाशः because you do not have a other word to have sandhi, right? So you should पृथ्वीभारनाशः इत्येव वक्तव्यं, न तु पृथ्वीभारनाशो. पृथ्वीभारनाशः. धन्यवादः. समस्तपदमस्ति, असमस्तपदं न. पृथ्वीभारनाशः इति समस्तपदम्. तु अत्रैव अहं स्थगयामि. अहं शान्तिमन्त्रं वदामि, तदनन्तरं प्रश्नाः सन्ति चेत् पृच्छन्तु. Please post this in the WhatsApp group, madam. It will be posted, महोदय. सर्वे म्यूट् भवन्तु. अहं शान्तिमन्त्रं वदामि, तदनन्तरं प्रश्नाः सन्ति चेत् पृच्छन्तु. ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्तिः शान्तिः शान्तिः. गुरुभ्यो नमः. प्रश्नाः सन्ति चेत् पृच्छन्तु इदानीं. Somewhere you said, ma'am, that sandhi avkash bhavati va na va. Just explain the concept again. Sandhi avkasha means what? See, here karya and alaya, you have a possibility of sandhi, right? You have conditions that are favoring sandhi because you have a in the end of the purvapada and a in the start of the uttarapada. Right. Can you do any sandhi here? Yeah, we can do the Savarna dirgha sandhi. So you have done it here. Now let us go to the next thing. Desha seva ityatra पूर्वपदस्य अन्तिमः वर्णः अ, उत्तरपदस्य प्रथमः वर्णः स. तयोर्मध्ये सन्धिः भवितुम् अर्हति वा? Not possible. So you write it that way. So you have to check whether the sandhi can happen. If it can happen, it is compulsory 100% you should do the sandhi. That's what I meant. When doing samasa, if there is a possibility of sandhi happening there, if there are favorable conditions for sandhi to happen, it's must that you should do the sandhi there. Acha, avkashah vidyate means that sandhi is possible. Yeah. Okay, all right. Thank you. Class was interesting, Mata. Mama bahu santoshena asti. Mata iti ma afvayati. Ma'am, can I ask something? Putri ityeva afvayati. Aham lagu महिला एव, अतः पुत्री इत्येव आह्वयतु. माता इति मास्तु. बहु उत्तमं भगिनी.
सम्यक् Ma'am, can I ask something? Will it be posted today, madam? Bhagini? It will be posted Hello, ma'am. PDF. Yeah, Right. don't. One second. Let me speak. It will be posted. Do not worry. I'll post it in the WhatsApp group, and also it will be uploaded to the drive by the Drive, coordinator. Not to worry. ಧನ್ಯವಾದಗಳು ಮಾತಾ ಧನ್ಯವಾದಗಳು. Just for my preparation only. Ma'am, one doubt is there. Yeah, Bhagini. Just now you said that if there is a possibility of doing the sandhi, you can do the sandhi, right? You cannot. You should. There is a But difference between when you can and you should. correct, You should correct, is correct. compulsory. Correct. So when we are identifying a samasta padam, then you said that there should not be any sandhi in between, no? Who said In the there should end, not be there sandhi? should. I never told there should not be sandhi. I In told the end, you there cannot. will. Yeah, you can speak. Yeah. That is no, but that is what I was wondering. When it is a samasta padam, how do you identify it? Okay. I will rephrase my. I will rephrase my question. Yeah. I'll just rephrase my question. You can tell it fully, and I will not talk for some time. No, 1 second, only 1 second. Yeah. I'm saying that when we are identifying this samasta padam, that time there should. How do you identify it that it's a samasta padam when there is? When there is no sandhi in between the first and the second one, the purva padam and the uttar padam. There is no sandhi in between them. I am wondering who told there is no sandhi. I never told it. I think you can go check the recordings. I just told. No. Okay. No. I just told how to identify a samasta pada. You will not find a vibhakti in the purva pada. I never told sandhi will not happen in samasa. I told okay. You cannot ask here whether a sandhi has taken place or samasa has taken place. Where there is samasa and there is a possibility of sandhi, they have to take place. Now you cannot ask me in karyalayaha whether there is samasa or sandhi. No, there are both samasa and sandhi are there. Okay. Karyalaya samasta pada. First there is possibility of samasa. That is the samasa because that is a samasta pada. There is a samasa happening there. In samasa procedure, in the process of doing samasa, you have a favorable condition for sandhi, and it is must and should that you should do sandhi in a samasa. It's not compulsory that you do a sandhi in a sentence. Like karyasya alayah asti, you can write, or you can do a savarna dirgha sandhi there, and it is left to you. It's at your discretion, but in samasa it's not at your discretion. It's a rule saying that you should do the sandhi there. If there is a possibility of sandhi in samasa, it's compulsory that you should do. It's not left to you whether to do or not. Hopefully I am helpful in giving you. Yes, we'll go ahead and then I'll surely know. Yeah. Thank you, ma'am. धन्यवादः भगिनी. बहु उत्तमं. Thank you so much. धन्यवादः. Absolutely excellent teaching.